देवैः। क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्योनामासीद सुषभामासीद मा त्वा हिगुंसीत् मा हिगुंसीत् निषसादधृतव्रतो वरुणः पस्त्यास्त्वा साम्राज्याय सुक्रतुः। देवस्य त्वा सवितः प्रसवे अश्विनोर्बाहुभ्याम् ऊष्णो हस्ताभ्याम् अश्विनार्भेषज्येन भेषज्येन एतसे ब्रह्मवर्चसायाभिषिञ्चामि। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वत्यै भेषज्येन यान्नाद्यायाभिषिञ्चामि। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियय्यससे बलायाभिषिञ्चामि। अर्यमणम् बृहस्पतिमिन्दन्तानाय चोदय वासम् विष्णुं सरस्वतीं सवितारम् च वाजिनम् सोमनुम् राजानम् वरुणमग्निमन्वारभामहे। आदित्यान् विष्णुं सूर्यम् ब्रह्माणम् च बृहस्पतिम्। देवस्य दासवितप्रसवेश्विनोर्बाहुभ्याम् पूष्णास्ताभ्याम् सरस्वत्यै वाजो यन्तर्यन्त्रेणाग्ने साम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पतेस्ता साम्राज्यानाभिषिञ्चामि। आदित्यास्ता पश्चादभिषिञ्चतु जागतेन छन्दसा विश्वे त्वा देवा उत्तरतः छन्दसा बृहस्पतिस्थोपरिष्टादभिषिञ्चतु कान्तेन छन्दसा इमा रुद्राय स्थिरधन्मने गिरः क्षिप्रेषवे देवाय स्वधाम्ने अषाढाय सहमानाय मीढुषे दिग्मायुधाय फलदा शृणोदना त्वादत्ते भेरद्रगन्धमेभिः। अर्हन् बिभर्षिमानस्तोके। सूर्यस्य सदृशाविलोकाः अभिनवेवावतरिक्षमेधा प्रजायै महिरद्रप्रजाभिः एवावभ्रावृषभचेकिताः यथा देवहतलेशेन हंसि आवनसूर्यो रुद्रेह बोधि बृहत्क्षेम विदते श्रीराः परिणो रुद्रस्य हेतिस्तु हि श्रुतम् मीढष्टमार्हन् बिभर्षि राजानम् तमुष्टिर्यस्त्रिषुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौमनसाय रुद्रन्नमो अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिवर्षणः। एते सहस्रमैतम् तान् यज्ञस्य मायया सर्वानवयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानाम् ग्रन्थिरसि रुद्रो मा विषान्तकः तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। हरिः ॐ। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सदाशिवसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे గురుపరంపరాం. ఈశ్వరానుగ్రహం వల్ల ప్రతి మాసము మనము ఆచరించే ఈ మాస శివరాత్రి అభిషేకము ఈ మార్గశిర మాసంలో ఉమాచంద్రమౌళీశ్వర స్వామి వారికి మహద్వైభవంగా ఆ కార్యక్రమం పూర్తయింది. అందులో పాల్గొనేటువంటి వాళ్ళందరూ కూడా ధన్యులు. వాళ్ళందరికీ కూడా పరమేశ్వరానుగ్రహం కలగాలని, స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషా, గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం, లోకా సమస్తా సుఖినో భవంతు. కాలే వర్షితు పర్జన్యః పృథివీ సస్యశాలిని, దేశోయం క్షోభరహితోహం, బ్రాహ్మణాः సంతు నిర్భయాः, అపుత్రాः పుత్రిణः సంతు, పుత్రిణः సంతు పౌత్రిణः, అధనాः సధనాः సంతు, జీవంతు శరదాం శతం. స్వస్తి.